श्रीगुरुभ्यो नमः अम्बा पञ्चरत्नस्तोत्रम् अम्बाशम्बरवैरितातभगिनी श्रीचन्द्रबिम्बानना बिम्बोष्ठीस्मितभाषिणी शुभकरी कादम्ब वाट्य ह्रीङ्काराक्षरमन्त्रमद्यसुभगश्रोणीनि तम्बाङ्किता मामम्बा पुरवासिनी भगवती हैरम्ब मातावतु कल्याणी कमनीयसुन्दरवपु कात्यायनी कालिका कालाशामलमे च कद्युतिमती कादित्रिपञ्चाक्षरी कामाक्षी करुणानिधि रण्यातिदावानला माम वासिनीं भगवती हे रम्भमातवतु भू काञ्चीकङ्कणहारकुण्डलवती कोटिकिरीटान्विता कन्दर्वाद्युतिकोटिकोटिसदना पीयूषकुम्भस्तना कौसुम्बारुणकाञ्चनाम्बरवृता कैलासवासप्रिया मामम्बापुरवासिनीं भगवती हेरम्ब मातावतु सा शुम्भनिशुम्भदैत्यशमनी या रक्तबीजाशनी या रक्त श्रीविष्णु सरोजनेत्रभवना या, श्री सरो या ब्रह्मवेद्यासनी या देवी मधुकैटभासुररिपुर् या महेशध्वंसिनी मामम्बापुरवासिनी भगवती हैरम्भ मातवतु श्रीविद्यापरदेवतादिजननी दुर्गाजयाचण्डिका ला श्री तिपुरेश्वरी शिवसती श्रीराजराजेश्वरी श्रीराज्ञी शिवदूतिकाशुतिनुता शृङ्गारचूडामणि मामम्बापुरवासिनीं भगवती हैरम्भ मातावतु अम्बा पञ्चकमद्भुतं पठति चेद्यो वा प्रभाते निशम् दिव्यैश्वर्यशतायुरुत्तममतिं विद्यां श्रियं शाश्वतं लब्ध्वा भूमितले स्वधर्मनिरतां श्रीसुन्दरी भामिनी अन्ते स्वर्गफलं लभे स विभूतैः संस्तूयमानो नर इति श्री अम्बा पञ्चरत्नस्तोत्रं सम्पूर्णम्